नमो भगवते सुदेवाय। सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तम् नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी ध्रुवमभिलषति व्यर्थमर्तिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्ध्वतिलगत्प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रकसितोल्लासं सुनासापुडम् गण्डोद्यन्मकराभकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाकुचदुष्कसङ्गदगदा शङ्गारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणगदाः चरन्तो भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विदूय क्लेशान् मे गुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे घ्राणम् श्रवणमभिधे चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द ദശകം 35 രാമായണ കഥ സുഗ്രീവ സഖ്യം മുതൽ नीतसुग्रीवमैत्रीं तदनु हनुमदा दुन्दुभे कायमुच्चैः चित्वाङ्गुष्ठेन भूयो लुलुविदयुगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवकादोद्यतमधुलबलं बालिनं व्याजवृत्त्या वर्षावेलामनैषी विरहतरलित त्वं मदङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियदा व्यूहितां वाहिनीं तां क्षणानावीक्ष्य दीक्षु द्रुतमददयिदा मार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कविभिरभिददा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गुरु दुरुचरव सम्बादि वाक्य प्रोतीर्णानोदीयं वीक्ष्य दद्वाङ्गुलीयं प्रक्षुद्योद्यानमक्षक्षपणचरणनख सोडबन्धो च सास्यं दृष्ट्वा प्लुष्ट्वा चलङ्गां चडिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादि प्रबलभक् कपि च मूचगक्रविक्रान्तभूमि चक्रोऽभिक्रम्य पारे जलधि निशिचरेन्द्रानुजा श्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यरोषप्रास्ते ज्ञायास्त्रे यास्त्रतेज त्रसदुदितगिरा लब्धवान् मध्यमार्गम् किशैशारान्दशुग्रोपाहृतगिरिनिकरैः सेतुमध्याप्य यादो यादुन्यामर्द्यदंश्रा नखशिखरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रचेत्रा वेगानागास्त्रबद्ध पदगपदिगरुन्मारुतैर्मोजितो भूः सौमित्री स्वस्त्रशक्ति प्रकृतिगलसत्सुर्बाधजानीत शैल घ्राणात् प्राणुन्नपेदो व्यगुर्नदी कुसृतिश्लाकिनं मेघनादं मायाक्षोभेषु वैभीषणभजनकृतस्तम्भनः कुम्भकर्णं सम्प्राप्तं कम्बितोर्वीतलमखिलचमुबद्धपक्षिणं व्यक्षिणोस्त्वं गृह्णन् जम्बारि सम्प्रेषितरथकवचौ रावणेनाभिदूद्यन् ब्रह्मास्त्रेणास्य बिन्दन् गलदधिम् अम्बलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवित समरमृदै अक्षतैर्ऋक्षसङ्घैः लङ्काभर्त्रा च सागं निजनगरमगा सप्रियः पुष्पकेण
प्रीतो दिव्याभिषेकै अयुधसमधिगान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाजा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवननिशिचरं प्रार्थयः शूद्रपाशं तावद्वाग्लीयगेहे कृतवसतिरूपासूदसीदासुतौ ते वाल्मीके त्वत्सुदोद्गापितमधुरहृदे यज्ञवाडे सीतां त्वय्याप्लुकामे किदिमविशदसौ त्वं च कालार्तितो भूः हेदो सौमित्रिकादि स्वयमदसरयो मग्ननिशेषभृत्यैः सागं नागं प्रयादो निजपदमगमो देववैकुण्ठमाद्यं सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषातिर्निरागस्त्य जनमपि भवेत् कामधर्मादिसक्त्याम् नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रियच्चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपदे व्याधुनुव्याधितापान् श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।